ॐ महाशास्त्रे नमः। ॐ महादेवाय नमः। ॐ महादेवसुताय नमः। ॐ अव्ययाय नमः। ॐ लोककर्त्रे नमः। ॐ लोकभर्त्रे नमः। ॐ लोकहर्त्रे नमः। ॐ परात्पराय नमः। ॐ त्रिलोकरक्षकाय नमः। ॐ धन्विने नमः। ॐ तपस्विने नमः। ॐ भूतसैनिकाय नमः। ॐ मन्त्रवेदिने नमः। ॐ महावेदिने नमः। ॐ मारुताय नमः। ॐ जगदीश्वराय नमः। ॐ लोकाध्यक्षाय नमः। ॐ अग्रण्ये नमः। ॐ श्रीमते नमः। ॐ अप्रमेयपराक्रमाय नमः। ॐ सिंहारूढाय नमः। ॐ गजारूढाय नमः। ॐ हयारूढाय नमः। ॐ महेश्वराय नमः। ॐ नानाशस्त्रधराय नमः। ॐ अनर्घाय नमः। ॐ नानाविद्याविशारदाय नमः। ॐ नानारूपधराय नमः। ॐ वीराय नमः। ॐ नानाप्राणिनिषेवकाय नमः। ॐ भूतेशाय नमः। ॐ भूतिदाय नमः। ॐ भृत्याय नमः। ॐ भुजंग आभरण उत्तमाय नमः। ॐ इक्षुधन्विने नमः। ॐ पुष्पबाणाय नमः। ॐ महारूपाय नमः। ॐ महाप्रभवे नमः। ॐ मायादेवीसुताय नमः। ॐ मान्याय नमः। ॐ महानीताय नमः। ॐ महागुणाय नमः। ॐ महाशैवाय नमः। ॐ महारुद्राय नमः। ॐ वैष्णवाय नमः। ॐ विष्णुपूजकाय नमः। ॐ विघ्नेशाय नमः। ॐ वीरभद्रेशाय नमः। ॐ भैरवाय नमः। ॐ षण्मुखध्रुवाय नमः। ॐ मेरुशृङ्गसमासीनाय नमः। ॐ मुनिसङ्घनिषेवकाय नमः। ॐ देवाय नमः। ॐ भद्राय नमः। ॐ जगन्नाथाय नमः। ॐ गणनाथाय नमः। ॐ गणेश्वराय नमः। ॐ महायोगिने नमः। ॐ महामायिने नमः। ॐ महाज्ञानिने नमः। ॐ महास्थिराय नमः। ॐ देवशास्त्रे नमः। ॐ भूतशास्त्रे नमः। ॐ भीमहासपराक्रमाय नमः। ॐ नागहाराय नमः। ॐ नागकेशाय नमः। ॐ व्योमकेशाय नमः। ॐ सनातनाय नमः। ॐ सुगुणाय नमः। ॐ निर्गुणाय नमः। ॐ नित्याय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराश्रयाय नमः। ॐ लोकाश्रयाय नमः। ॐ गणाधीशाय नमः। ॐ चतुष्षष्टिकलामयाय नमः।
ॐ ऋग्यजुस्सामधर्वणरूपिणे नमः। ॐ मल्लकासुरभञ्जनाय नमः। ॐ त्रिमूर्तये नमः। ॐ दैत्यमदनाय नमः। ॐ प्रकृतये नमः। ॐ पुरुषोत्तमाय नमः। ॐ कालज्ञानिने नमः। ॐ महाज्ञानिने नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ कल्पवृक्षाय नमः। ॐ महावृक्षाय नमः। ॐ विद्यावृक्षाय नमः। ॐ विभूतिदाय नमः। ॐ संसारतापविच्छेत्रे नमः। ॐ पशुलोकभयङ्कराय नमः। ॐ रोगहन्त्रे नमः। ॐ प्राणधात्रे नमः। ॐ परगर्वविभञ्जनाय नमः। ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः। ॐ नीतिमते नमः। ॐ पापभञ्जनाय नमः। ॐ पुष्कलापूर्णासंयुक्ताय नमः। ॐ परमात्मने नमः। ॐ सताङ्गतये नमः। ॐ अनन्त आदित्यसङ्काशाय नमः। ॐ सुब्रह्मण्य अनुजाय नमः। ॐ बलिने नमः। ॐ भक्तानुकम्पिने नमः। ॐ देवेशाय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। ॐ श्रीपूर्णा पुष्कलाम्बा समेत श्रीहरिहरपुत्र अय्यप्पस्वामिने नमः। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ಬ್ರಹ್ಮಾನಂದಂ ಪರಮಸುಖದಂ ಕೇವಲಂ ಜ್ಞಾನಮೂರ್ತಿಂ ದ್ವಂದ್ವಾತೀತಂ ಗಗನಸದೃಶಂ ತತ್ವಮಸ್ಯಾದಿಲಕ್ಷ್ಯಂ ಏಕಂ ನಿತ್ಯಂ ವಿಮಲಮಚಲಂ ಸರ್ವಧಿ ಸಾಕ್ಷಿಭೂತಂ ಭಾವಾತೀತಂ ತ್ರಿಗುಣರಹಿತಂ ಸದ್ಗುರುಂ ತಂ ನಮಾಮಿ. ఓం శ్రీ గురుభ్యో నమః. శ్రీ హరిహరపుత్రుడు అయ్యప్ప స్వామి వారి సేవలో స్వామి భక్తుడు రమణగానం చేసిన సహస్రనామ స్తోత్రావళి, అష్టోత్తర శతనామావళి, కొన్ని మధుర గీతాలు. ధ్యానమూలం గురోర్మూర్తిం, పూజామూలం గురోర్పదం, మంత్రమూలం గురోర్వాక్యం, మోక్షమూలం గురో కృపా. యస్య స్మరణమాత్రేణ సద్యః పాపం ప్రణశ్యతి సద్గురుం తం అహం వందే పూర్ణానందైక విగ్రహం. ఓం శ్రీ గురుభ్యో నమః. ఓం ఆస్యామకోమల విశాలతనూ విచిత్రవాసోవసానమరుణోత్పలవామహస్తం ఉత్తుంగరత్నమకుటం కుటిలాగ్రకేశం శాస్తారమిష్టవరదం శరణం ప్రపద్యే. ఓం శివపుత్రో మహాతేజ శివకార్యదురంధరః శివప్రదః శివజ్ఞానీ శైవధర్మసురక్షితః శంఖధారీ సురాధ్యక్షశ్చంద్రమౌళీ సురోత్తమః కామేశः కామతేజస్వీ కామాదిఫలసంయుతः కళ్యాణः కోమలాంగశ్చ కళ్యాణఫలదాయకः కరుణాబ్ధిः కర్మదక్షः కరుణారససాగరः జగత్ప్రియో జగద్రక్షో జగదానందదాయకः
ಜಯಾದಿಶಕ್ತಿ ಸಂಸೇವ್ಯೋ ಜನಾಹ್ಲಾದೋ ಜಿಗೀಷುಕಃ ಜಿತೇಂದ್ರಿಯೋ ಜಿತಕ್ರೋಧೋ ಜಿತದೇವಾರಿಸಂಘಕಃ ಜೈಮಿನ್ಯಾದಿಮುನಿಸ್ಸೇವ್ಯೋ ಜರಾಮರಣನಾಶಕಃ ಜನಾರ್ದನಸುತೋ ಜ್ಯೇಷ್ಠೋ ಜ್ಯೇಷ್ಠಾದಿಗಣಸೇವಿತಃ ಜನ್ಮಹೀನೋ ಜಿತಾಮೋಹೋ ಜನಕೇನಾಭಿಪೂಜಿತಃ ಪರಮೇಷ್ಟಿಃ ಪಶುಪತಿಃ ಪಂಕಜಾಸನಪೂಜಿತಃ ಪುರಹಂತಾ ಪುರತ್ರಾತಾ ಪರಮೈಶ್ವರ್ಯದಾಯಕಃ ಪವನಾದಿಸುರೈಃ ಸೇವ್ಯಃ ಪಂಚಬ್ರಹ್ಮಪರಾಯಣಃ ಪಾರ್ವತೀತನಯೋ ಬ್ರಹ್ಮ ಪರಾನಂದಃ ಪರಾತ್ಪರಃ ಬ್ರಹ್ಮಿಷ್ಠೋ ಜ್ಞಾನನಿರತಃ ಗುಣಗುಣನಿರೂಪಕಃ ಗುಣಾಧ್ಯಕ್ಷೋ ಗುಣನಿಧಿ ಗೋಪಾಲೇನಾಭಿಪೂಜಿತಃ ಗೋರಕ್ಷಕೋ ಗೋಧನಶ್ಚ ಗಜಾರೂಢೋ ಗಜಪ್ರಿಯಃ ಗಜಗ್ರೀವೋ ಗಜಸ್ಕಂಧೋ ಗಭಸ್ತಿಗೋಪತಿಪ್ರಭುಃ ಗ್ರಾಮಪಾಲೋ ಗಜಾಧ್ಯಕ್ಷೋ ದಿಗ್ಗಜೇನಾಭಿಪೂಜಿತಃ ಗಣಾಧ್ಯಕ್ಷೋ ಗಣಪತಿಃ ಗವಾಂಪತಿಃ ಅಹರ್ಪತಿಃ ಜಟಾಧರೋ ಜಲನಿಭೋ ಜೈಮಿನ್ಯೈರಭಿಪೂಜಿತಃ ಜಲಂಧರಣಿಹಂತಾ ಚ ಸೋಣಾಕ್ಷಃ ಸೋಣವಾಸಸಃ ಸುರಾಧಿಪೋ ಶೋಕಹಂತಾ ಶೋಭಾಕ್ಷಃ ಸೂರ್ಯತೇಜಸಃ ಸುರಾರ್ಚಿತಃ ಸುರೈರ್ವಂಜಃ ಸೋಣಾಂಗಸ್ಯಲ್ಮಲೀಪತಿಃ ಸಜ್ಜೋತಿಃ ಶರವೀರಘ್ನಃ ಶರಶ್ಚಂದ್ರನಿಭಾನನಃ ಸನಕಾದಿಮುನಿಜ್ಞೇಯಃ ಸರ್ವಜ್ಞಾನಪ್ರದೋ ವಿಭುಃ ಹಲಾಯುಧೋ ಹಂಸನಿಭೋ ಹಾಹಾಹೂಹೂ ಮುಖಸ್ತುತಃ ಹರಿರ್ಹರಪ್ರಿಯೋ ಹಂಸೋ ಹರ್ಯಕ್ಷಾಸನತತ್ಪರಃ ಪಾವನಃ ಪಾವಕನಿಭೋ ಭಕ್ತಪಾಪವಿನಾಶಕಃ ಭಸಿತಾಂಗೋ ಭಯತ್ರಾತಾ ಭಾನುಮಾನ್ ಭಯನಾಶನಃ ತ್ರಿಪುಂಡ್ರಧಾರಿ ತ್ರಿನಯನಃ ತ್ರಿಪುಂಡ್ರಾಂಕಿತಮಸ್ತಕಃ ತ್ರಿಪುರಘ್ನೋ ದೇವವರೋ ದೇವಾರಿಕುಲಸಂಹೃತಃ ದೇವಸೇನಾಧಿಪಸ್ತೇಜಃ ತೇಜೋರಾಶಿರ್ದಶಾನನಃ ದಾರುಣೋ ದೋಷಹಂತಾ ಚ ದೋರ್ದಂಡೋ ದಂಡನಾಯಕಃ ಧನುಷ್ಪಾಣಿಧರಾಧ್ಯಕ್ಷೋ ಧನಿಕೋ ಧರ್ಮವತ್ಸಲಃ ಧರ್ಮಜ್ಞೋ ಧರ್ಮನಿರತೋ ಧನುಃಶಾಸ್ತ್ರಪರಾಯಣಃ ಸ್ಥೂಲಕರ್ಣಸ್ಥೂಲತನುಸ್ಥೂಲಾಕ್ಷೋ ಸ್ಥೂಲಬಾಹುಕಃ ತನೂತ್ತಮಃ ತನುತ್ರಾಣಃ ತಾರಕಸ್ತೇಜಸಾಂ ಪತಿಃ ಯೋಗೀಶ್ವರೋ ಯೋಗನಿಧಿ ಯೋಗಿನೋ ಯೋಗಸಂಸ್ಥಿತಃ ಮಂದಾರವಾಟಿಕೋ ಮತ್ತೋ ಮಲಯಾಚಲವಾಸಭೂಃ ಮಂದಾರಕುಸುಮಪ್ರಖ್ಯೋ ಮಂದಮಾರುತಸೇವಿತಃ ಮಹಾಭಾಸೋ ಮಹಾವಕ್ಷಾ ಮನೋಹರಮದಾರ್ಚಿತಃ ಮಹೋನ್ನತೋ ಮಹಾಕಾಯೋ ಮಹಾನೇತ್ರೋ ಮಹಾಹನೋ ಮರುತ್ಪೂಜ್ಯೋ ಮಾನಧನೋ ಮೋಹನೋ ಮೋಕ್ಷದಾಯಕಃ ಮಿತ್ರೋ ಮೇಧಾಮಹೋಜಸ್ವಿ ಮಹಾವರ್ಷಪ್ರದಾಯಕಃ ಭಾಷಕೋ ಭಾಷ್ಯಶಾಸ್ತ್ರಜ್ಞೋ ಭಾನುಮದ್ಭಾನುತೇಜಸಃ ಭವಾನೀಪುತ್ರಕೋऽಭಿಷಗ್ಭವತಾರಣಕಾರಣಃ ನೀಲಾಂಬರೋ ನೀಲನಿಭೋ ನೀಲಗ್ರೀವೋ ನಿರಂಜನಃ ನೇತ್ರತ್ರಯೋ ನಿಷಾದಜ್ಞೋ ನಾನಾರತ್ನೋಪಶೋಭಿತಃ ರತ್ನಪ್ರಭೋ ರಮಾಪುತ್ರೋ ರಮಯಾ ಪರಿತೋಷಿತಃ ರಾಜಸೇವ್ಯೋ ರಾಜಧನೋ ರಣದೋರ್ದಂಡಮಂಡಿತಃ ರಮಣೋ ರೇಣುಕಾಸೇವ್ಯೋ ರಜನೀಚರದಾರುಣಃ ಈಶಾನಯಿಭರಾಟ್ ಸೇವ್ಯ ಈಷಣತ್ರಯನಾಶನಃ ಇಡಾವಾಸೋ ಹೇಮನಿಭೋ ಹೈಮಪ್ರಾಕಾರಶೋಭಿತಃ ಹರಿಹರಾತ್ಮಜೋ ಹಂಸೋ ಹಯಗ್ರೀವೋ ಹಯಪ್ರಿಯಃ ಹಾಟಕಸ್ಫಟಿಕಪ್ರಖ್ಯೋ ಹಂಸಾರೂಢೇನ ಸೇವಿತಃ ವನವಾಸೋ ವನಾಧ್ಯಕ್ಷೋ ವಾಮದೇವೋ ವರಾನನಃ ವೈವಸ್ವತಪತಿರ್ವಿಷ್ಣುಃ ವಿರಾಟ್ ರೂಪೋ ವಿಶಾಲವಾನ್ ವೇಣುನಾದೋ ವರಗ್ರೀವೋ ವರಾಭಯಕರಾನ್ವಿತಃ ವರ್ಚಸ್ವಿ ವಿಪುಲಗ್ರೀವೋ ವಿಪುಲಾಕ್ಷೋ ವಿನೋದವಾನ್ ವೈಣವವನವಾಸಶ್ಚ ವಾಮದೇವೇನ ಸೇವಿತಃ ವೇತ್ರಹಸ್ತೋ ವೇಷನಿಧಿಃ ವಂಸದೇವೋ ವರಾಂಗಕಃ ಹ್ರೀಂಕಾರೋ ಹ್ರೀಂಮನಾಹೃಷ್ಟೋ ಹಿರಣ್ಯೋ ಹೇಮಸಂಭವಃ ಹುತಾಸೋ ಹುತನಿಷ್ಪನ್ನೋ ಹುಂಕಾರಾಕೃತಿಸುಪ್ರಭುಃ ಹವ್ಯವಾಹೋ ಹವ್ಯಕರಶ್ಚ ಅಟ್ಟಹಾಸೋ ಪರಾಹತಃ ಅಣುರೂಪೋ ರೂಪಕರಶ್ಚ ಅಜರೋ ಅತನುರೂಪಕಃ ಹಂಸಮಂತ್ರಶ್ಚ ಹುತಭುಕ್ ಹೇಮಾಂಬರಸುಲಕ್ಷಣಃ ನೀಪಪ್ರಿಯೋ ನೀಲವಾಸಾ ನಿಧಿಪಾಲೋ ನಿರಾತಪಃ ಪ್ರೋಢಹಸ್ತಸ್ತಪಸ್ತ್ರಾತ್ರಸ್ತಪೋ ರಕ್ಷಸ್ತಪಾಹ್ವಯಃ ಮೂರ್ಧಾಭಿಷಿಕ್ತೋ ಮಾನಧನೋ ಮಂತ್ರರೂಪೋ ಮೃಡೋ ಮನುಃ ಮೇಧಾವಿ ಮೇಧಸೋ ಮುಷ್ಣುರ್ಮಕರೋ ಮಕರಾಲಯಃ ಮಾರ್ತಾಂಡೋ ಮಂಜುಕೇಶಶ್ಚ ಮಾಸಪಾಲೋ ಮಹೌಷಧಿ ಶ್ರೋತ್ರಿಯ ಶೋಭಮಾನಶ್ಚ ಸವಿತಾ ಸರ್ವದೇಶಿಕಃ ಚಂದ್ರಹಾಸಸ್ಯ ಮಸ್ಸಕ್ತಸ್ಯ ಶಿಭಾಸಃ ಸಮಾಧಿಕಃ
सुदन्तः सुकपोलश्च षड्वर्णः सम्पदोऽधिपः गरळकालकण्ठश्च गोनेत्रा गोमुखप्रभुः कौशिककालदेवस्य क्रोशकक्रौञ्च भेदकः क्रियाकरकृपालश्च करवीरकरोरुह कन्दर्पदर्पहारी च कामदाता कपालकः कैलासवासो वरदो विरोचनो विभावसुः बभ्रुवाहो बलाच्छक्षो फणामणिविभूषणः सुन्दरः सुमुखः स्वच्छः सभासश्च सभाकरः सरानिवृत्तः सङ्क्राप्तः शरणागतपालकः तीक्ष्णदंष्टो दीर्घजिह्वः पिङ्गळाक्षः पिशाचः अभेद्यश्चाङ्गदार्ढ्यश्च भोजपालो च भूपतिः गृध्रनासोऽविशर्यश्च दिग्देहो दैन्यदाहकः बडबापूरितमुखो व्यापको विषमोचकः हसन्तः समरक्रुद्धः पुङ्गवः पङ्कजासनः विश्वदर्पो निश्चिताज्ञो नागाभरणभूषितः भरतो भैरवाकारो भरणो वामनक्रियः सिंहास्य सिंहरूपश्च सेनापतिसकारकः सनातनः सिद्धरुचिः सिद्धधर्मपरायणः आदित्यरूपापदघ्न अमृताम्बोदिवासभूः युवराजो योगिवर्यो उषस्तेजावुडुप्रभः देवादिदेवो दैवज्ञत्ताम्रोष्टत्ताम्रलोचनः पिङ्गळाक्षः पिञ्चचूडः फणामणिविभूषितः भुजङ्गभूषणो भोगो भोगानन्दकरो अभयः पञ्चहस्तेन सम्पूज्य पञ्चबाणेन सेवितः भवः सर्वभानुमयः प्राजापत्यस्वरूपकः स्वच्छन्दश्छन्दशास्त्रज्ञो दान्तो देवमनुप्रभुः दशभुक्षदलाढ्यो दानवानां विनाशनः सहस्राक्षस्य तनिष्पन्नस्य तानन्दसमागमः गरुडाद्रिवासो गम्भीरो गन्धग्राहो गणेश्वरः गण्डकावासो गोमेधो गोकुलैः परिवारितः परिवेशः पदज्ञानी प्रियङ्गुद्रुमवासकः गुहावासो गुरुवरो वन्दनीयो वदान्यकः वृत्ताकारो वेणुपाणि वीणादण्डधरो हरः हैमिल्यो होतृसुभगो हौत्रज्ञश्चौजसां पतिः पवमानप्रजातन्तुप्रदो दण्डविनाशनः निमील्यो निमिषार्धज्ञो निमिषाकारकारणः लिगुडाभोलिडाकारो लक्ष्मीवञ्जो वरप्रभुः इडाज्ञः पिङ्गळावासः सुषुम्नामध्यसम्भवः भिक्षाटनो भीमवच्चा वरकीर्तिः सभेश्वरः वाचातीतो वरनिधिः परिवेत्रो प्रमाणकः अप्रमेयो अनिरुद्धश्च अनन्त आदित्यवर्चसः वेषप्रियो विषग्राहो वरदानकरोत्तमः विपिनो वेदसारस्य वेदान्तैः पारितोषितः वक्रागमो वक्रवाचो बलदाता विमानवान् वज्रकान्तो वंशवरो वटुरक्षा विशारदः पप्रक्रीडो विप्रपूज्यो वेलाराशिश्चलालकः क्रोडास्य क्रोडनेत्रश्च कोलाहलकपालभृत् कञ्जरीटो मञ्जुवासा क्रियामाणक्रियाप्रदः क्रीडानाथः कीलहस्तक्रोशमानः कुलान्तकः खनको होतृभागश्च खवासः खचरखगः गणको गुणनिर्दुष्टो गुणच्चागः कुशाधिपः पाटलः पत्रधारी च फालासः पुत्रवर्धनः पितृसच्चरितः पेष्टुः पापभस्मा पुनः शुचिः फालनेत्रः पुल्लकेशः पुल्लकल्हारभूषितः फणिसेव्यः पट्टभद्रः पटुर्वाङ्मिवयोधिकः चोरनाट्यश्च चोरवेषः चोरग्नश्चौर्यवर्धनः चञ्चलाक्षश्चामरको मरीचिर्मन्दगामिकः मृडाभोमेशबाहुश्च मैथिल्यो मोचको मनुः मनुरूपो मन्त्रदेवो मन्त्रराशिर्महादृढः स्तूपिज्ञो धनदाता च देववञ्जश्च तारणः यज्ञप्रियो यमाध्यक्षो इभक्रीडैभेक्षणः दधिप्रियो दुरादर्शो दारुफालो दनूजः दामोदरो दामधरो दक्षिणामूर्तिरूपकः शचीपूज्यः शङ्खकर्णश्चन्द्रचूडो मनुप्रियः गुडरूपो गुडाकेशः कुलधर्मपरायणः कालकण्ठो गाढगात्रो गोत्ररूपः कुलेश्वरः आनन्दभैरवाराच्छो हयमेधफलप्रदः दध्यन्नासक्तः हृदयो गुडान्नप्रीतमानसः घृतान्नासक्तः हृदयो गौराङ्गो गर्वभञ्जकः गणेशपूज्यो गगनो गणानां पतिगर्जितः
चन्महीनस्य शिरदस्य तॄणां पतिरङ्गिसः चराचरमयस्यान्तस्य रभेशस्य तातपः वीराराज्यो वक्रगमो वेदाङ्गो वेदसञ्चरः पर्वतारोहणपूषा परमेश प्रजापतिः भावज्ञो भवरोगघ्नो भवसागरतारणः चिदग्निदेहश्चिद्रूपश्चिदानन्दश्चिदाकृतिः नाट्यप्रियो नरपतिर्नरनारायणार्चितः निषादराजो निहारो नेष्टा निष्ठुरभाषणः निम्नप्रियो नीलनेत्रो नीलाङ्गो नीलकेशकः सिंहाक्षः सर्वविघ्नेशः सामवेदपरायणः सनकादिमुनिज्ञेयः सर्वरीशः षडाननः सुरूपः सुलभः स्वर्गस्य चीनाधेन पूजितः काकिनः कामदहनो दग्धपापोधराधिपः दामग्रन्थीशतस्त्रीशः तन्त्रीपालश्च तारकः ताम्राक्षस्तीक्ष्णदंष्टश्च तिलभोज्यतिरोदरः माण्डुकर्णो मृडाधीशो मेरुवर्णो महोदरः मार्ताण्डभैरवाराज्यो मणिरूपो मरुद्वः माशप्रियो मधुपानो मृणालो मोहिनीपतिः महाकामे सनयनो माधवो मदगर्वितः मूलाधाराम्बुजावासो मूलविद्यास्वरूपकः स्वाधिष्ठानमयस्वस्थस्वस्तिवाक्यश्रुवायुधः मणिपूराब्जनिलयो महाभैरवपूजितः अनाहताब्जरसिको ह्रीङ्काररसपेशलः भ्रूमध्यवासो भ्रूकान्तो भरद्वाजेन पूजितः सहस्राराम्बुजावासः सविता सामवाचकः मुकुन्दश्च गुणातीतो गुणपूज्यो गुणाश्रयः धन्यश्च धनवृद्धाहो धनदानकराम्बुजः महाशयो महातीतो मायाहीनो मदर्चितः माठरो मोक्षफलदो मद्वैरिकुलनाशनः पिङ्गळः पिञ्चचूडश्च पिसितासपवित्रकः पायसान्नप्रियः पर्वपक्षमासविभाजकः वज्रभूषो वज्रकायो विरिञ्चो वरवक्षसः विज्ञानकलिका बृन्दो विश्वरूपप्रदर्शकः डम्बघ्नो दमघोषघ्नो दासपालस्तपोजसः द्रोणकुम्भाभिषिक्तश्च द्रोहिणाशस्त्रपातुरः महाधीरेन्द्रवरदो महासंसारनाशनः लाकिनी हाकिनी लब्धो लवणाम्बोधितारणः काकिनः कालपासग्नः कर्मबन्धविमोचकः मोचको मोहनिर्भिन्नो भक्ताराज्यो बृहत्तनुः अक्षयो अक्रूरवरदो वक्रागमविनाशनः डाकिनः सूर्यतेजस्वी सर्वभूषश्च सद्गुरुः स्वतन्त्रः सर्वतन्त्रेशो दक्षिणामूर्तिरूपकः चित्सदानन्दकलिकः प्रेमरूपप्रियङ्करः मिथ्याजगदधिष्ठानो मुक्तिदो मुक्तिरूपकः मुमुक्षुः कर्मफलदो मार्गदक्षो च कार्मणः महाबुद्धो महाशुद्धः सुखवर्णः सुखप्रियः सोमप्रियः सुरप्रीतः पर्वाराधनतत्परः अजपोजनहंसश्च अलपाणिप्रपूजितः अर्चितावच्यसो वाङ्मी वीरवेषो विधुप्रियः लास्यप्रियो लयकरो लाभालाभविवर्जितः पञ्चाननः पञ्चगुरुः पञ्चयज्ञफलप्रदः परशुहस्तः पावकेशः पर्जन्यसमगर्जितः पापारिः परमोदारः प्रजेशः पङ्कनाशनः नष्टकर्मा नष्टवैरा इष्टसिद्धिप्रदायकः नागाधीशो नष्टपापः इष्टनामविधायकः सामरस्योऽप्रमेयस्य पाषण्डी पर्वतप्रियः पञ्चकृच्छः परोपेतः पञ्चपञ्चातिशायिकः पद्माक्षः पद्मवदनः पापकाभप्रियङ्करः कार्तस्वराङ्गो गौराङ्गो गौरीपुत्रो गणेश्वरः आश्लिष्टश्लिष्टवपुषः सीतां सुशुभदीदितिः दक्षध्वंसो दक्षकरो वरः कात्यायिनीसुतः सुमुखो मार्गणो गर्भो गर्वभङ्गः कुशासनः कुलपालपतिश्रेष्ठः पवमानप्रजाधिपः दर्शप्रियो दर्विकारो दीर्घकायो दिवाकरः भेरीनादप्रियो वृन्दो बृहत्सेनो सुपालकः सुब्रह्मा ब्रह्मरसिको रसज्ञो रजिताद्रिभाः तिमिरघ्नो मिहिराभो महानीलसमप्रभः श्रीचन्दनविलिप्ताङ्गः श्रीपुत्रः श्रीतरुप्रियः लाक्षावर्णोलसत्कर्णो रजनीध्वंसि सन्निभः बिन्दुप्रियो अम्बिकापुत्रो बैन्दवो बलनायकः
आपन्नतारकस्तप्तः तप्तकृच्छफलप्रदः मरुद्वृधो महाखर्वः चिरावासः सिखिप्रियः आयुष्मान् अनघो धूतो आयुर्वेदपरायणः हंसश्च परमो हंसः अवधूताश्रमप्रियः आसुवेगो अश्वहृदयो हैधैर्यफलप्रदः सुमुखो दुर्मुखो विघ्नो अविघ्नो विघ्नविनाशकः आर्यानाथो अर्यमाभासः फल्गुणः पार्वतीप्रियः अरातिघ्नो घनग्रीवो ग्रीष्मसूर्यसमप्रभः किरीटिकल्पशास्त्रज्ञकल्पानलविधायकः ज्ञानविज्ञानफलदो विरिञ्चारिविनाशनः वीरमार्ताण्डवरदो वीरबाहुश्च पूर्वजः वीरसिंहासनो विज्ञो वीरकार्योऽस्त्रदानवः नरवीरसुहृद्भ्राता नागरत्नविभूषितः वाचस्पतिः पुरारातिः संवर्तः समरेश्वरः उरुवाङ्मिरुमापुत्र उडुलोकसुरक्षकः शृङ्गाररससम्पूर्णः सिन्धूरतिलकाङ्कितः कुङ्कुमाङ्कितसर्वाङ्गः कालकेयविनाशनः मत्तनागप्रियो नीतो नागगन्धर्वपूजितः सुस्वप्नबोधको बोधो गौरी दुःस्वप्ननाशनः चिन्ताराशिपरिध्वंसी चिन्तामणिविभूषितः चराचरजगत्स्रष्टा चलत्कुण्डलकर्णयुगु मुकुरास्यो मूलनिधि निधिद्वयनिषेवितः नीराजनप्रीतमना नीरनेत्रोनयप्रदः केदारेशः किरातश्च कालात्मा कल्पविग्रहः कल्पान्तभैरवाराध्यः काकपत्रशरायुधः कलाकाष्ठस्वरूपश्च ऋतुवर्षादिमासवान् दिनेशमण्डलावासो वासवेन प्रपूजितः बहुलस्तम्भकर्मज्ञः पञ्चाशद्वर्णरूपकः चिन्ताहीनश्चिदाक्रान्तश्चारुफालो बलायुधः बन्धूककुसुमप्रख्यः परगर्वविभञ्जनः विद्वत्तमो विरादग्नः सचित्रश्चित्रकार्मुकः सङ्गीतलोलुपमनः स्निग्धगम्भीरगर्जितः तुङ्गवक्त्रस्तवरसो अभ्राभो भ्रमरेक्षणः लीलाकमलहस्ताब्जो बालकुन्दविभूषितः लोध्रप्रसवशुद्धाभः शिरीषकुसुमप्रियः त्रासत्राणकरस्तत्त्ववाक्यार्थबोधकः वर्षीयांश्च विधातव्यो वेदान्तप्रतिपादकः मूलभूतो मूलतत्त्वो मूलकारणविग्रहः आदिनाथो अक्षयफलपाणिजन्मपराजितः गानप्रियः गानलोलः महेशो विज्ञमानसः गिरिजास्तन्यरसिको गिरिराजवरसुतः पीयूषकुम्भहस्ताब्जः पाशश्चागश्चिरन्तनः सुधालालसवक्त्राब्जः सुरद्रुमफलेप्सितः रत्नहाटकभूषाङ्गो रावणादिप्रपूजितः कनत्काले स सुप्रीतः क्रौञ्चगर्वविनाशनः अशेषजनसम्मोहः आयुर्विद्याफलप्रदः अवबद्धदुकूलाङ्गो हारालङ्कृतकन्धरः केतकीकुसुमप्रीतः कलभैः परिवारितः केकाप्रियः कार्तिकेयः सारङ्गनिनदप्रियः चातकालापसन्तुष्टः चमरीमृगसेवितः आम्रकूटाद्रिसञ्चारः आम्नायफलदायकः अक्षसूत्रधृतपाणिः अक्षिरोगविनाशनः मुकुन्दपूज्यो मोहाङ्गो मुनिमानसतोषितः तैलाभिषिक्तसुशिरः तर्जनीमुद्रदर्शनः तटातकामनप्रीतः तमोगुणविनाशनः अनामयो अनादर्शः अर्जुनाभहुतप्रियः षाण्गुण्यपरिसम्पूर्णः सप्ताश्वादिग्रहैः स्तुतः वीतशोकः प्रसादज्ञः सप्तप्राणवरप्रदः सप्तार्चिस्त्रिनयनः त्रिवेणीफलदायकः कृष्णवर्मा वेदमुखो दारुमण्डलमज्जगः वीरनूपुरपादाब्जो वीरकङ्कणपाणिमान् विश्वमूर्तिः शुद्धमुखः शुद्धभस्मानुलेपनः शुम्भध्वंसिनि सम्पूज्यो रक्तकुम्भकुलान्तकः निषादादिस्वरप्रीतो नमस्कारफलप्रदः भक्तारिपञ्चतादायी सज्जीकृतशरायुधः अभयङ्करमन्त्रज्ञः कुब्जिकामन्त्रविग्रहः धूम्रास्त्रउग्रतेजस्वी दशकण्ठविनाशनः आसुगायुधहस्ताब्जो गदायुधकराम्बुजः पाशायुधसुपाणिश्च कपालायुधसद्भुजः सहस्रमूर्धवदनो सहस्रद्वयलोचनः नानाहेतिधनुष्पाणिः नानास्तिभूषणप्रियः आस्यामकोमलतनुः
आरक्तापाङ्गलोचनः द्वादशाः क्रतुप्रीतः पौण्डरीकफलप्रदः आप्तोर्यामक्रतुमयः जयनादिफलप्रदः पशुबन्धफलदाता वाजपेयात्मदैवतः आब्रह्मकीटजननावनात्मने चम्पकप्रियः पशुपाशविभागज्ञः पतिज्ञानप्रदायकः कल्पेश्वरः कल्पवर्यो जातवेदप्रभाकरः कुम्भीश्वरः कुम्भपाणिः कुङ्कुमाक्तललाटकः शिलीन्ध्रपत्रसङ्कासः सिंहवक्त्रप्रमर्दनः कोकिलध्वनिता कर्णीकालनाशनतत्परः नैयायिकमतघ्नश्च बौद्धसङ्घविनाशनः हेमाब्जाहृतपाणिश्च होमसन्तुष्टमानसः पितृयज्ञस्य फलदः पितेव जनरक्षकः पदातिकर्मनिरतः पृषदाज्यप्रदायकः महासुरवधोद्युक्तः स्वास्त्रप्रत्यस्त्रवर्षकः महावर्षतिरोधानो नागादृतकराम्बुजः नमः स्वाहा वषट्स्रौषट्पल्लवप्रतिपादकः मिहिरसदृशग्रीवो मिहिरसदृशस्तवः तन्त्रीवादनहस्ताग्रः सङ्गीतप्रियमानसः चिदं समुकुरावासी मणिकूटाद्रिसञ्चरः लीलासञ्चारतनुकः लिङ्गशास्त्रप्रवक्तकः राकेन्दुज्युतिसम्पन्नो यागकर्मफलप्रदः मैनाकगिरिसञ्चारी मधुवंशविनाशनः ताळखण्डपुरावासा तमालनिभतेजसः ॐ श्रीपूर्णा पुष्कलाम्बा समेत श्रीहरिहरपुत्र अय्यप्पस्वामिने नमः।